ॐ शं शनैश्चराय नमः। श्रीपरमात्मने नमः। विनियोगः। ॐ अस्य श्रीमहाकालशनि मृत्युञ्जयस्तोत्रमन्त्रस्य पिप्पलादऋषि अनुष्टुप्छन्दो महाकालशनिर्देवता तं बीजं मायसी शक्तिः कालपुरुषायेति कीलकम् मम अकाल अपमृत्युनिवारणार्थे पाठे विनियोगः। श्रीगणेशाय नमः। ॐ महाकालशनिमृत्युञ्जयाय नमः। नीलाद्रिशोभाञ्चितदिव्यमूर्तिः खड्गो त्रिदण्डी सरचापहस्तः शम्भुर्महाकालशनिः पुरारिर्जयत्यशेषासुरनाशकारी मेरुपृष्ठे समासीनं सामरस्ये स्थितं शिवं प्रणम्य शिरसा गौरी पृच्छति स्म जगद्धिदं। पार्वती उवाच भगवन् देवदेवेश भक्तानुग्रहकारकः अल्पमृत्युविनाशाय यत्त्वया पूर्वसूचितं तदेव त्वं महाबाहो लोकानां हितकारकम् अमूर्तिप्रभेदस्य महाकालस्य साम्प्रतं शनेर्मृत्युञ्जयस्तोत्रं ब्रूहि मे नेत्रजन्मनः अकालमृत्युहरणम् अपमृत्युनिवारणं शनिमन्त्रप्रभेदाये तैर्युक्तं यत् स्तवं शुभं रतीनां चतुर्यन्तं नमोऽन्तं मनुनायुधम्। श्रीशङ्कर उवाच नित्ये प्रियतमे गौरी सर्वलोकहिते गुह्याद्गुह्यतमं दिव्यं सर्वलोकोपकारकं शनिमृत्युञ्जयस्तोत्रं प्रवक्ष्यामि तवाधुना सर्वमङ्गलमाङ्गल्यं सर्वशत्रुविमर्दनं सर्वरोगप्रशमनं सर्वपद्विनिवारणं शरीरारोग्यकरण आयुवद्विकरं नृणां यदि भक्तासि मे गौरी गोपनीयं प्रयत्नतः गोपितं सर्वतन्त्रेषु तच्छृणुष्व महेश्वरी ऋषिन्यासं करन्यासं देहन्यासं समाचरेत् महोग्रं मूर्धनि विन्यस्य मुखे वैवस्वतं न्यसेत् गले तु विन्यसेद् मन्दं बाहोर्महाग्रहं न्यसेत् हृदि न्यसेद् महाकालं गुह्ये कृस्तनुं न्यसेत् जान्वोऽम्बुरुचरं न्यस्य पादयोस्तु शनैश्चरम् एवं न्यासविधि कृत्वा पश्चात् कालात्मनः शनैः न्यासं ध्यानं प्रवक्ष्यामि तनौ सवार्या पठेन्नरः कल्पादियुगभेदाश्च कराङ्गान्यासरूपिणः कालात्मनो न्यसेद्ग्रात्रे मृत्युञ्जय नमोऽस्तु ते मन्वन्तराणि सर्वाणि महाकालस्वरूपिणः भावयेत् प्रत्यङ्गे महाकालाय ते नमः भावयेत् प्रभवाद्यब्दान् शीर्षे कालजिते नमः नमस्ते नित्यसेव्याय विन्यसे दयनेभ्रुवो शौर्ये च नमस्तेस्तु गण्डयोर्विन्यसेद्धृतून् रावणं भावये दक्षिणोर्नमः कृष्णनिभाय च महोग्राय नमो भारतं तथा श्रवणयोर्न्यसेत् नमो वै दुर्निरीक्षाय चास्मिनं विन्यसेन्मुखे नमो नीलमयूखाय ग्रीवायां कार्तिकं न्यसेद् मार्गशीर्षन्यसेद् बाहुर्महारौद्रस्य ते नमः ऊर्ध्वलोकनिवासाय पौषं तु हृदये न्यसेद् नमः कालप्रबोधाय माघं वै चोदरेन्यसेद् मन्दगाय नमो मेढे न्यसेद् फाल्गुनं तथा पूर्वोऽन्यसेत् चैत्रमाष्टं नमः शिवोऽष्टवाय च वैशाखं विन्यसेत् जान्वोर्नमः संवर्तकाय च जङ्गयोर्भावयो ज्येष्ठं भैरवाय नमस्तथा आषाढं पाद्योश्चैव शनये च नमस्तथा कृष्णपक्षं च क्रूराय नमः आपादमस्तके न्यसेदाशीर्षपादान्ते शुक्लपक्षं ग्रहाय च न्यसेन्मूलं पादयोश्च ग्रहाय शनये नमः नमः सर्वजिते चैव तोयं सर्वाङ्गुलौ न्यसेद्गुल्फद्वये विश्वं नमः शुष्कतराय च विष्णुभं भावये जङ्घ्यो भयशिष्टतमाय ते जानुद्वये धनिष्ठा च न्यसेत् कृष्णरुचे नमः उरुद्वये वारुणार्न्यसेत् कालाभृते नमः पूर्वभाद्रं न्यसेत् मेढे जटाजूटधराय च पृष्ठ उत्तरभाद्रं च करालाय नमस्तथा रेवतीं च न्यसेन्नाभो नमो मन्दराय च गर्भदेशे न्यसेद्रस्त्रं नमः श्यामतराय च नमो भोगस्य
श्री नित्यं यमं स्तनयुगे न्यषेद् न्यषेत् कृत्तिकां हृदये नमस्तैलप्रियाय च रोहिणी भावयेद्धस्ते नमस्ते खड्गधारिणे मृगं न्यषेत् तद्धाम हस्ते त्रिदण्डोल्लसिताय च दक्षोर्ध्वभावयेद्रौद्रं नमो वै बाणधारिणे पुनर्वसु समुद्ध नमो वै चापधारिणे इष्यं न्यषेत् दक्षिबाणौ नमस्ते हरमन्यवे कार्पण्यषेद् महाबाहो चोग्रचापायते नमः मघां विभावयेत् कण्ठे नमस्ते भस्मधारिणे मुखे न्यषेद् भगर्च च नमः क्रूरग्रहाय च भावये दक्षिणाशाय अर्यमाणस्य योगिने भावये द्वामनाशायां हस्तकृच्छं धारिणे नमः स्वाष्ट्रं न्यषेद् दक्षिकर्णे कृष्णरान्नप्रियायते स्वातिं न्यषेद् वामकर्णे नमो ब्रह्ममयायते विशाखां च दक्षिणेत्रे नमस्ते ज्ञानदृष्टये विष्कुम्भं भावये शीर्षे सन्ध्यौ कालायते नमः प्रीतियोगं भ्रुवौ सन्धौ महामन्दं नमोऽस्तु ते नेत्रयो सन्धवायुष्मद्योगं भीष्मायते नमः सौभाग्यं भावयेन्नाशान् सन्धौ फलाशनाय च शोभनं भावयेत् कर्णे सन्धौ पिण्यात्मने नमः नमः कृष्णयातिखण्डं हनुसन्धौ विभावयेत् नमो निर्मांसदेहाय शुकुर्माणं शिरोधरे धृतिं न्यषेत् दक्षिबाहौ पृष्ठे छायासुताय च तन्मूलसन्धौ शूलं च न्यषेत् उग्रायते नमः तत्कूर्परे न्यषेत् गण्डे नित्यानन्दायते नमः वृद्धिं तन्मणिबन्धे च कालज्ञाय नमो न्यषेत् ध्रुवं तदङ्गुलीमूलौ सन्धौ कृष्णायते नमः व्याघातं भावयेद् वाम बाहुपृष्ठे कृशाय च हर्षणं तन्मूलसन्धौ भूतसन्तापिने नमः तत्कूर्परे न्यषेत् वज्रं सानन्दाय नमोऽस्तु ते सिद्धिं तन्मणिबन्धे च न्यषेत् कालाग्नये नमः व्यतिपातं कराग्रेषु न्यषेत् कालकृते नमः वरीयांशं दक्षिपार्श्वसन्धौ कालात्मने नमः परिघं भावयेद् वाम पार्श्वसन्ध्यो नमोऽस्तु ते न्यषेत् दक्षोरुसन्धौ च शिवं वै कालसाक्षिणे तज्जानौ भावयेत् सिद्धिं महादेहायते नमः साध्यं न्यषेत् तद्गुल्फौ सन्ध्यौ घोरायते नमः न्यषेत् दत्तङ्गुलीसन्धौ शुभं रौद्रायते नमः न्यषेद्वामरुसन्धौ च शुल्ककालविदे नमः ब्रह्मयोगं च तज्जानु न्यषेत् सद्योगिने नमः इन्द्रं तद्गुल्फसन्धौ च योगाधीशायते नमः न्यषेत् तदङ्गुलीसन्धौ नमो भव्याय वै धृतं कर्मणि बहुकर्णं भावयेद्यज्वने नमः बालवं भावयेद्रक्ते संहारकः नमोऽस्तु ते कौलवं भावयेदस्थिन् नमस्ते सर्वभाक्षिणे तैतिलं भावयेन्माशी आममांसप्रियायते गरं न्यषेद् पद्पायां च सर्वाग्राशायते नमः न्यषेद्वणिजं मज्जाया सर्वान्तकनमोऽस्तु ते वीर्ये विभावये दिष्टिं नमो मन्युग्रतेजसे रुद्रमित्रपितृवशु वारिण्येतास्य पञ्च च मुहूर्तास्य दक्षपादनखेषु भावयेन्नमः खगेशाय च खस्थाय खेचराय स्वरूपिणे पुरुहूतशतमखै विश्वविधो विदुस्तथा मुहूर्ताश्चं वामपादौ नखेषु भावयेन्नमः सत्यव्रताय सत्याय नित्यसत्याय ते नमः सिद्धेश्वर नमस्तुभ्यं योगीश्वर नमोऽस्तु ते वह्नि नक्तस्तराशैव वरुणार्यमयोनकान् मुहूर्तास्य दक्षहस्तौ नखेषु भावयेन्नमः लग्नोदयाय दीर्घाय मार्गिणे दक्षपृष्ठये वक्राय चातिक्रूराय नमस्ते वामदृष्टये वामहस्तनखेष्वन्त्यर्वर्णेशाय नमोऽस्तु ते गिरिशाहिर्बुधन्यपूषा जपस्तृष्टाश्च भावयेत् राशिभोक्त्री राशिगायो राशिभ्रमणकारिणे राशिनाथाय राशीनां फलदात्रे नमोऽस्तु ते यमाग्निचन्द्रादिति जविद्राश्च विभावयेत् ऊर्ध्वं हस्तदक्ष नखेष्वत्यकालाय ते नमः
तुलो उच्चस्थाय सौम्याय नक्रकुम्भग्रहाय च समीरत्वष्टजीवांशु विष्णुतिग्मद्युतिन्यसेद् ऊर्ध्वामहस्तनखेष्वन्यग्रनिवारिणे तुष्टाय च वरिष्ठाय नमो राहु सखाय च रविवारं ललाटे च नशेद्भीमदृशे नमः सोमवारं नशेदाशे नमो मृतप्रियाय च भौमवारं नशेद स्वान्ते नमो ब्रह्मस्वरूपिणे मेढं नशेद सौम्यवारं नमो जीवस्वरूपिणे वृषणे गुरुवारं च नमो मन्त्रस्वरूपिणे भृगुवारं मलद्वारे नमः प्रलयकारिणे आदियो शनिवारं च निर्माशाय नमोऽस्तुते घटिकानिषेधकेशेषु नमस्ते सूक्ष्मरूपिणे कालरूपं नमस्तेस्तु सर्वपापप्रणाशक त्रिपुरस्थवदार्थाय शम्भुजाताय ते नमः नमः कालशरीराय कालनुन्नाय ते नमः कालहेतो नमस्तुभ्यं कालनन्दाय वै नमः अखण्डदण्डमानाय त्वनाद्यन्ताय वै नमः कालदेवाय कालाय कालकालाय ते नमः निमेषादिमहाकल्प कालरूपं च भैरवं मृत्युञ्जय महाकालं नमस्यामि शनैश्चरं दातारं सर्वभव्यानां भक्तानां भयङ्करं मृत्युञ्जय महाकालं नमस्यामि शनैश्चरं कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जय महाकालं नमस्यामि शनैश्चरं कर्तारं ग्रहजातानां फलानाम् अघकारिणं मृत्युञ्जय महाकालं नमस्यामि शनैश्चरं सर्वेषामेव भूतानां सुखदं शान्तमव्ययं मृत्युञ्जय महाकालं नमस्यामि शनैश्चरं कारणं सुखदुःखानां भावाभावस्वरूपिणं मृत्युञ्जय महाकालं नमस्यामि शनैश्चरम् अकालमृत्युहरणम् अपमृत्युनिवारणं मृत्युञ्जय महाकालं नमस्यामि शनैश्चरं कालरूपेण संसारो भक्त्यन्तं महाग्रहं मृत्युञ्जय महाकालं नमस्यामि शनैश्चरं दुर्निरीक्षं स्थूलरोमं भीषणं दीर्घलोचनं मृत्युञ्जय महाकालं नमस्यामि शनैश्चरं ग्रहाणां ग्रहभूतं च सर्वग्रहनिवारणं मृत्युञ्जय महाकालं नमस्यामि शनैश्चरं कालस्य वशगा सर्वे न कालः कश्चिद्वशः तस्मात् त्वा कालपुरुषं प्रणतोऽस्मि शनैश्चरं कालदेवो जगत्सर्वं काल एव विलीयते कालरूपं स्वयं शम्भु कालात्मा ग्रहदेवता चण्डीशो रुद्रडाकिन्याक्रान्तश्चण्डीश उच्यते विद्युदाकलितो नद्यां समारूढोरसाधिपः चण्डीश शुक्लसंयुक्तो जिह्वाया ललितं पुनः क्षतजस्तामशिशोभिस्थिरात्मा विद्युदायुतः नमोऽनन्ते मनुरित्येषो शनितुष्टिकर शिवे आद्यन्ते अष्टोत्तरशतं मनोमेन जपेन्नरः यः पठेत् शृणुयाद्वापि ध्यात्वा सम्पूज्य भक्तितः तस्य मृत्योर्भयं नैव शतवर्षावधिप्रिये ज्वरा सर्वे विनश्यन्ति दद्रुविस्फोटकच्छुका दिवा शौर्यं स्मरेत् रात्रौ महाकालं यजन् पठेत् जन्मर्थे च यदा शौर्यर्जपेत् वेगदेवा जपेत् अर्धसहस्रकं द्वितीये द्वादशे मन्दे तनौ वा चाष्टमेऽपि वा तत्तद्राशौ भवेत् यावत् पठेत् तावतीनावधि चतुर्थे दशमे वापि सप्तमे नवपञ्चमे गोचरे जन्मलग्नेशे दशाश्वन्तर्दशाशु गुरुलाघौ ज्ञानेन पठेदावृत्तिसङ्ख्या शतमेकं त्रयं वाथं शतयुग्मं कदाचन आपदस्तस्य शक्ष्यन्ति पापानि च जयं भवेत् महाकालालये पीठे अथवा जलसन्निधौ पुण्यक्षेत्रे स्थमूले तैलकुम्भाग्रहो गृहे नियमेनैकभक्तेन ब्रह्मचर्येण मौनिना श्रोतव्यं पठितव्यं च साधकानां सुखावहं परं स्वस्त्यनं पुण्यं स्तोत्रं मृत्युञ्जयाधिपं कालक्रमेण कथितं न्यासक्रमं समन्वितं प्रातःकाले शुचिर्भूता पूजायां च निशामुखी पठतां चैव दुष्टेभ्यो व्याघ्रसर्पादितो भयं नागितो न जलाद्वाशे देशे देशान्तरे तवा न काले मरणं तेषां नापमृत्युभयं भवेत् आयुर्वर्षशतं साग्रं भवन्ति च जीविनः नातः परतरं स्तोत्रं शनितुष्टिकरं महत् शान्तिकं शीघ्रफलदं स्तोत्रमेतन्मयोदितं तस्मात् सर्वप्रयत्नेन यदि चेदात्मनोहितं कथनीयं महादेवी नैवा भक्तस्य कस्यचित्।